गच्छामि। हार्दिक शुभकामनाएं। आं महाराज, अहं दृष्टवान्। धन्यवादः। प्रणवानंद महोदय उपस्थित। अस्तु अस्तु, स्वागतं महोदय। सम्यक्, आरम्भं कुर्मः। आम्। वयं भारतीयः स्वभूमिं नमामः। परं धर्म एकं सदा मानयामः। यदर्थं धनं जीवनं चार्पयामः। प्रियं भारतं सदा वन्दनीयम्। अद्य अत्र अस्मिन् विवेकदर्शन संस्कृतभारती च 10 दिवसीय संस्कृत भाषा शिक्षणम् अद्य समापन समारोहे सर्वेभ्यः नमो नमः, सुस्वागतं च। प्रोफेसर गोपबंधु मिश्र, जो वाराणसी काशी हिंदी विश्वविद्यालय स्थित है, और श्री प्रणवानंद महोदय, जो दक्षिण बंग पश्चिम बंग संस्कृत भारती कार्यकर्ता च। श्री विश्वजित प्रामाणिक, जो संस्कृत कार्यकर्ता शिक्षक है। और आज आई एम सॉरी, इसके बारे में थोड़ा भी हिंदी में भी बताऊंगा। आई एम नॉट दैट कन्वर्सेंट टिल नाउ, आई एम ट्राइंग टू लर्न। तो बाकी सभी लोग को आपको सुस्वागतम इस वर्ग पर। अद्य एक शताब्दी पूर्वं योगाचार्य स्वामी विवेकानंद महोदय आलमड़ा स्थित तत् शिष्य श्री शरच्चंद्र चक्रवर्ती उनको एक पत्र लिखितवान्। उक्त पत्र मध्ये स्वामी विवेकानंद महोदय लिखितवान् इति जीव ईश्वरः स्वरूपत अभेदः, तयोः सेवा प्रेम रूपकर्मण अभेद। अयम एव विशेषः जीवे जीव बुद्धया यह सेवा समर्पित स दया न प्रेम। यद आत्मबुद्धया जीव सेव्यते तत्प्रेम। आत्मन ही प्रेमास्पदत्वं श्रुति स्मृति प्रत्यक्ष प्रसिद्धत्वात्। आत्मा इति सर्वगः सर्व अंतर्यामी सर्वस्य आत्मरूपेण अवस्थितः सर्वेश्वरः एव लक्ष्यकृतः। स तु समष्टिरूपेण सर्वेषां प्रत्यक्षः। अर्थात स्वामी विवेकानंद ने बताए थे, जो ये जीव के अंदर जीवी शिव है, जीव के अंदर हम लोग जो भी सेवा करते हैं शिव का सेवा है। उस रूप से शिव का ज्ञान से जीव का सेवा। हम लोग आज जो संस्कृत भारती में विवेक दर्शन के साथ सभी लोग से स्वागत हम है। स्वामी जी का जो आशा था, इच्छा था भारतवर्ष के लिए,
संस्कृत पठन उसका चर्चा के लिए हम लोग आगे बढ़े। इस ख्याल रखते हुए हम लोग सभी लोग मिलके एक कुछ संक्षिप्त बहुत छोटा सा प्रयास। आई एम वेरी सॉरी जब मुझे ये सीखने का सुविधा मिला था, पर मैं किसी विशेष जरूरी कारणवश भारत सरकार के कारण मैं दिल्ली जाने के कारण इस सत्र में संभव उपस्थित नहीं हो पाया, इसलिए मैं ठीक से नहीं सीख पाया। मैं आगे इसका चर्चा जारी रखूंगा। मैं इन सभी को बहुत धन्यवाद जनाऊंगा, श्री गोपबंधु मिश्र जी, श्री प्रणवानंद जी, श्री विश्व प्रामाणिक और विवेक दर्शन के जो परिचालक संचालक डॉक्टर श्री मनीष श्रीवास्तव महोदय और श्री नित्य श्रीवास्तव महोदय, जिन लोगों ने विशेष रूप से इसका जो तकनीकी भाग किया है, और श्रीमती सुमना चौधरी महोदया, जिन्होंने ये सब कुछ व्यवस्थापन कर चुके हैं। अभी मैं इस सत्र को शुरू करने के लिए मैं श्रीमती सुमना चौधरी महोदय को मैं आगे उनको बताता हूँ। श्रीमती सुमना चौधरी महोदया, कृपया वदतु, संचालन करोतु। महाराज प्रणामः। प्रथमम् अहं श्रीरामकृष्णदेवः श्री शारदा माता स्वामी विवेकानन्दं च प्रणामं ज्ञापयित्वा अहं शुभसूचनं करोमि। अहं सुमना चौधरी अनुष्ठानस्य सञ्चालिका। अहं प्रधान अतिथि प्रधानवक्ति महोदयम् अपि प्रणामं ज्ञापयामि। अनन्तरम् अहम् आह्वयामि अनिता भगिनीम्, अनिता मित्र भगिनीम् आह्वयामि। दीपप्रणाममन्त्रः गायतु कृपया। कल्याणी भगिनी अपि दीपप्रज्वलनं करोतु। दृश्यते सर्वेभ्यो नमो नमः। दृश्यते इति। आम्। मम वदतु। नामो अनितामित्रः। वदतु वा? वदामि वा? आमां वदतु। मम नामो अनितामित्रः। अहम् एका शिक्षिका। अहं पश्चिमबङ्गे हुगलीमण्डलस्य चुचुरानगरे निवसामि। अहम् इदानीं दीपप्रणाममन्त्रं वदामि। दीपज्योतिः परं ब्रह्म, दीपज्योतिः जनार्दनः, दीपज्योति हरेत् पापं, दीपज्योति नमोस्तुते, शुभं करोति कल्याणम्, आरोग्यं धनसम्पदा, शत्रुबुद्धि विनाशाय, दीपज्योति नमोस्तुते। नमो नमः। धन्यवादः। आम्, उत्तमम्। इदानीम् अहं रूपा मुखोपाध्याय महोदयाम् आह्वयामि। सरस्वती वन्दना गायतु कृपया। रूपा मुखोपाध्याय। नास्ति, अस्ति तो रूपा मुखोपाध्याय। रूपा महोदय अस्ति, किन्तु न किमपि श्रूयते, न श्रूयते। न श्रूयते। अस्तु महोदय, अग्रे चालयतु। आम्। अनन्तरं
सुशान्तो महोदय अस्माकं ध्येयमन्त्रं श्रावयति। शक्तिवन्दना आं रूपा मुखोपाध्याय। धवला या श्वेतपद्मासना या वीणावरदण्डमण्डितकरा या शुभ्रवस्त्रावृता या ब्रह्माच्युतशङ्कर प्रभृतिवि देवै सदा वन्दिता। न श्रूयते। आन्तर्जालिकसमस्या अस्ति, अहं चिन्तयामि। रूपा भगिनी। अग्रे चालयामः। आं धन्यवाद रूपा भगिनी। न श्रूयते, नेट्वर्क् समस्या अस्ति, अहं चिन्तयामि। इदानीं सुशान्त महोदयम् अहम् आह्वयामि, ध्येयमन्त्रं श्रावयतु। सर्वे नमो नमः। मम नाम सुशांत चक्रवर्ती। अहम शिक्षकः अस्मि। आसाम राज्यस्य गुवाहाटी मंडले मम गृहम् अस्ति। अद्य मम संस्कृतं ध्येयमन्त्रं गायामि। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा सदा ध्यायामि। ध्येयामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रचाराय निजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्त वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। नमो नमः। धन्यवादः महोदय। इदानीम् अहं डॉक्टर विश्वजित् महोदयं प्रार्थयामि, अतिथीनां परिचयं कारयतु महोदय। वन्दे संस्कृतमातरम्। सर्वेषां हार्दिकं स्वागतम्। 10 दिनानि यावत् वयं सम्भाषणवर्गे सर्वे भागग्रहणं कृतवन्तः। अद्य अस्य 10 दिवसीय संस्कृतसम्भाषणवर्गस्य समारोपकार्यक्रमः। अस्माकं बहु सौभाग्यम् अस्ति, कारणम् अस्मिन् समारोपकार्यक्रमे अस्माकं कृते विशेषं मार्गदर्शनं कर्तुम् अस्मासु उपस्थितः अस्ति ज्ञाननगरी वाराणसी ततः प्रोफेसर गोपबन्धु मिश्र महोदयः। महोदयस्य अत्यन्तं हार्दिकं स्वागतं। महोदयः काशी हिंदू विश्वविद्यालयस्य संस्कृत विभागस्य अध्यापकः अस्ति। महोदयः व्याकरणशास्त्रे अत्यन्तं निपुणः अस्ति।
बहूनां ग्रन्थानां लेखकः अस्ति। महोदयस्य इतोपि विशेषपरिचयद्वयं। प्रथमं तु महोदयः मासत्रयात् पूर्वं सोमनाथ विश्वविद्यालयस्य कुलपतिरूपेण सेवां कृतवान्। पुनश्च प्रोफेसर गोपबन्धु मिश्र महोदयः अस्माकं संस्कृतभारत्याः समग्र भारतस्य अखिल भारतीय अध्यक्षः अस्ति। महोदयः अस्माकं मध्ये उपस्थितः अस्ति इति वयं सर्वेपि अस्माकम् एतत् पुण्यम् अत्यन्तं सौभाग्यम् इति वयं चिन्तयामः। महोदयस्य पुनरपि स्वागतम्। पुनश्च अस्मासु उपस्थितः अस्ति संस्कृत सेवा करणीया इति भावेन यः महोदयः संपूर्ण जीवनं समर्पितवान्, सः अस्माकं प्रधानवक्त्री महोदयः श्री प्रणवनंद महोदयः। महोदयस्यपि हार्दिकं स्वागतम्। महोदयः बहूनां कार्यकर्तॄणां प्रेरकः अस्ति। अस्माकं पश्चिमबङ्गराज्ये संस्कृतस्य प्रवाहः प्रचलति, तदर्थं कारणीभूतः महोदयः। आदिनं केवलं संस्कृतचिन्तनम्। अतः एतादृशः महान् कश्चन महोदयः संस्कृतसेवकः सर्वेषां प्रेरणाभूतः उपस्थितः अस्ति कारणेन वयमपि अत्यन्तं पुण्यम् अस्माकं सौभाग्यमिति वयं चिन्तयामः। अस्तु, सर्वेषां पुनरपि अस्माकम् अस्मिन् कार्यक्रमे महाराजाः सन्ति, अस्य सम्भाषणवर्गस्य प्राणभूताः, अन्ये वर्गस्य छात्राः सन्ति, अन्य दर्शकाः अपि सन्ति। सर्वेषां कृते स्वागतं। धन्यवादाः। धन्यवादः विश्वजित। इदानीम् अनुष्ठानस्य प्रारम्भे अहं सुभद्रा भगिनीम् आह्वयामि एकं संस्कृतगीतं श्रावयितुम्। सर्वेभ्यः नमो नमः। अहं सुभद्रा घोष। अहं पश्चिमबङ्ग राज्यस्य हुगली मण्डले चुचुरा इति नामे निवसामि। अहं शारदा संघ चुचुरास्य आजीवन सदस्या। अहम् एकं संस्कृत गीतं गायामि। कालिदासु जने जने कंठे कंठे संस्कृतं, कालिदासु जने जने कंठे कंठे संस्कृतं, ग्रामे ग्रामे नगरे नगरे गेहे गेहे संस्कृतं, ग्रामे ग्रामे नगरे नगरे गेहे गेहे संस्कृतं, कालिदासु जने जने कंठे कंठे संस्कृतं, सरला भाषा मधुरा भाषा दिव्या भाषा संस्कृतं, सरला भाषा मधुरा भाषा दिव्या भाषा संस्कृतं, मुनि जनवाणी कवि जनवाणी प्रिय जनवाणी संस्कृतं, मुनि जनवाणी कवि जनवाणी प्रिय जनवाणी संस्कृतं, कालिदासु जने जने कंठे कंठे संस्कृतं, बसतौ बसतौ रामचरितं प्रियजन भाषा संस्कृतं, बसतौ बसतौ रामचरितं प्रियजन भाषा संस्कृतं, स्थाने स्थाने भारत देशे सदने सदने संस्कृतं, स्थाने स्थाने भारत देशे सदने सदने संस्कृतं, कालिदासु जने जने कंठे कंठे संस्कृतं, मुनिजन वाञ्छा कविजन वाञ्छा प्रियजन वाञ्छा संस्कृतं, मुनिजन वाञ्छा कविजन वाञ्छा प्रियजन वाञ्छा संस्कृतं, वदने वदने काय क्षेत्रे
वार्तालापे संस्कृतां वदने वदने काव्यसेते वार्तालापे संस्कृतां कालिदासो जने जने कंठे कंठे संस्कृतां कालिदासो जने जने कंठे कंठे संस्कृतां सर्वेभ्यः नमो नमः। धन्यवादः। धन्यवादः सुभद्रा भगिनी। अहमपि वयमपि ग्रामे ग्रामे नगरे नगरे संस्कृतस्य प्रचारस्य कृते नवदृढसङ्कल्पं वयं कुर्मः, एतत् चिन्तयामि। अनन्तरम् अहं कल्याणी भगिनी आह्वयामि, गीताश्लोकान् आवृत्तिं करोतु कृपया। कल्याणी रथ महोदय। महोदय एकनिमिषम् श्रूयते महोदय? आं श्रूयते। नमो संस्कृताय सर्वेभ्यः नमो नमः। मम नाम कल्याणी रथ। अहं हुगली जिला कुन्नगरे निवसामि। अहम् एका अवसरप्राप्ता शिक्षिका। इदानीं संस्कृतभारत्या पत्राचार द्वारा संस्कृतं माध्यमेन अहं तृतीयवर्गस्य शिक्षा परीक्षा दास्यामि। अहम् इदानीं गीता पञ्चश्लोका शृणुयामि। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ एकादशोऽध्यायः विश्वरूपयोगो नाम पञ्चदशश्लोकतः 19 त्रिष्टुप् छन्दः। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषीश्च सर्वा न श्रूयते। पुनर्वदामि। न श्रूयते। महोदय अग्रे वदतु। अग्रे फोन अग्रिमं श्लोकं वदतु। न फोन आगत्य पुनः न अग्रिमं श्लोकं वदतु। नेक्स्ट श्लोकं वदतु। कल्याणी महोदय नेक्स्ट श्लोकं वदतु। न श्रूयते। स्पष्टतया न श्रूयते। महोदय अग्रे चालयतु। तस्याः दूरवाणी आगच्छति। कोऽपि दूरवाणीं कुर्वन् अस्ति। अस्तु। अनन्तरं माता शारदादेव्याः चरणे बाककुसुमै श्रद्धाञ्जलिम् अर्पणं करोति इदानीं श्री विकासकुण्डु महोदयः।
सर्वेभ्यो नमो नमः। सुप्रभातम्। अहम मम नाम विकास। अहम इदानीं दिल्ली नगरे निवसामि। अहम अवसरप्राप्त सैनिक। अद्य अहम जगज्जननी माता शारदा देवी विषये किंचित वदामि। जगज्जननी माता शारदा देवी पश्चिम बंग प्रदेशे बांकुरा जनपदे जरम्बाटी ग्रामे त्रिपञ्चशत पूर्वे 1800 वर्षे डिसेम्बर मासे द्वाविंशति दिवसे आविर्भूता अभवत्। तस्या माता श्यामासुंदरी देवी तथा पिता रामचंद्र मुखर्जी महोदय आसीत्। माता शारदा देवी भगवान श्री रामकृष्ण देवस्य लीला संगिनी आसीत्। वयं सर्वे तस्या पुत्रा। माता अस्माकम् उपदेशयति कदापि कस्यापि दोषं न पश्यतु मा कुरु। ईश्वर हि सर्वभूतानां हृदये तिष्ठति। सा जातिभेदं न करोति। सा उक्तवती यथा शरत मम पुत्र तथा आमजाद मम पुत्र। माता अनंत रूपिणी, अनंत गुणवती, अनंत नाम्नी। सा ही सीता, राधा, माता मेरी, जगद्धात्री, सरस्वती च। माता शारदा ही जयंत दुर्गा इति स्वामी विवेकानंद उक्तवान्। माता सर्वेभ्यो रक्षतु इति मम प्रार्थना। प्रणव मंत्र वदतु। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता ह्या सर्वविद्या स्वरूपां तां शारदां प्रणमाम्यहम्। धन्यवाद। अस्तु महोदय, धन्यवादः। अधुना किञ्चित् भिन्नविषयं प्रति गच्छामि। महोदय क्षम्यताम्। दूरवाण्यां समस्या अस्ति, अहं पठामि न शक्नोमि। अस्तु अस्तु, अन्ते इदानीं अन्ते वदतु। पश्यामः महोदय, अन्ते पश्यामः। इदानीं वयं श्रीरतन महोदयेन सह श्रीमती रुम्झुम् महोदयस्य संस्कृतेन गृहस्य गृहिणी वार्तालापं वयं शृणुमः। भवद्भ्यः सर्वे नमस्कारम्। मम नाम रतन। अहं संगणकं तन्त्रज्ञम् अस्मि। मम नवदिल्ली नगरे मम गृहम् अस्ति। सर्वाम् उद्देश्ये मम प्रणमाञ्जलि। मम नाम रुम्झुम। अहं गृहिणी अस्मि। अद्य वयं संस्कृत सम्भाषणं करोमि। रुम्झुम, अहं किं करोति? रुम्झुम, भवती किं करोति? अहं पुष्पं चिनोमि, तत् पूजां करोमि। रतन, भवान् किं करोति? अहम् अद्य पत्रिका पठामि, तः कार्यालयपर्यन्तं गच्छामि। भवान् अद्य कदा कार्यालयं गच्छति?
अद्य सार्धनववादने कार्यालयं गच्छामि। भवती अद्य स्वल्पाहार हेतु किं किं व्यञ्जनं करोति? अद्य अहं स्वल्पाहार हेतु अङ्गनकं सूत पुत्रोऽस्ति। भवान् तव उपसङ्गणकं श्रुत उत्पत्तिकास्य उपरि अस्ति। सत्य। भवती अद्य सान्ध्य सप्तवादने मम पञ्चमित्राणि भोजनार्थम् आगच्छन्ति। उत्तमम् उत्तमम्। तव मित्राणि कृते अहम् अद्य पञ्चव्यञ्जनं करोमि। अस्तु। उत्तमम्। किन्तु गृहे पर्याप्तं रसगोलम् अस्ति? भवान् चिन्ता न करोति, गृहे पर्याप्तं रसगोलकम् अस्ति। अति उत्तमम्। धन्यवादः। धन्यवादः। बहु उत्तमं, बहु उत्तमम्। इदानीं धन्यवादः। महुआ लाहिड़ी भगिनीम् अहम् आह्वयामि इदानीं। 10 दिवसीय वर्गस्य स्व अनुभवम् इदानीं वदतु भगिनी। सर्वेस्य नमो नमः। मम नाम महुआ अस्ति। अहं गुरुग्रामे वसति। अहं प्रबन्धशास्त्र विशेषज्ञा अस्ति। अहं संस्कृतं भाषा रुचि अस्ति। अहं भविष्यकालं संस्कृतं पठिष्यामि। धन्यवाद। धन्यवादः भगिनी। अनन्तरम् अहं लतिका महोदयं प्रार्थयामि, शुभाषितद्वयं वदतु कृपया। सर्वेभ्यः नमो नमः। मम नाम लतिका। अहं शिक्षिका अस्ति। अहम् अद्य श्लोकद्वयं प्रस्तौमि। प्रथम श्लोक सुभाषितं गृह्यतानि। पिबन्ति नद्या स्वमेव नाम्भ स्वयं न खादन्ति फलानि वृक्षा नादन्ति सस्यं खलु वारिवाः परोपकाराय सतां विभूत्य। द्वितीय श्लोक नीतिशतकं गृह्यतानि। येषां न विद्या न तपो न दानं ज्ञानं न शीलं गुणो न धर्म हेमर्तलोके भुवि भारभूता मनुष्यरूपेण मृगाः चरन्ति। द्वितीय श्लोके चाणक्यनीति गृह्यतानि। प्रियवाक्ये प्रदानेन सर्वे तुष्यन्ति जन्तवः तस्माद् तदेव वक्तव्यं वचने का दरिद्रता। नमो नमः। धन्यवाद। बहुश्रवणं, धन्यवादः। डॉक्टर मोनीश महोदयम् अहम् अधुना आह्वयामि। महोदय इदानीं स्वानुभवं श्रावयति। सर्वे नमो नमः। मम नाम मनीष श्रीवास्तवः अस्ति। अहं वैद्यः अस्मि। मम चिकित्सालयं नाम बलरामपुर मंडल चिकित्सालयम् अस्ति। एषः चिकित्सालयम् उत्तर प्रदेशस्य लखनऊ नगरे अस्ति। अहं
चिकित्सालय परिसरे निवसामि। अहं मूलतः प्रयागवासी अस्मि। मम गृहे मम परिवारस्य 5 जनाः निवसति। अहं गतवर्षे यथा वयं जानामि कोविड रोगस्य इति नाम्ना आपदा भवति। कोविड रोगस्य विषाणु एक रोगस्य श्वसनेन बहिर्गमत्। तदेन अन्य रोगस्य श्वासे प्रविशन्ति। अतः कोविड संक्रामक रोग भवति। कोविड रोगस्य लक्षणाः ज्वरः, खांसी, पीड़ा इत्यादि भवति। यस्य निदानम् अहं सूच्यौषधिं ददामि, यथा पैरासिटामोल, सेट्रिजिन, जिंक डॉक्सीसाइक्लिन इत्यादि औषधं ददामि। कोविड रोगस्य रोगथामस्य अहं पुनः पुनः हस्तप्रक्षालनं करोति। 2 गज दूरी आवश्यकम्, अति आवश्यकम्। धन्यवादः। बहु धन्यवादः महोदय। इदानीम् अहम् अद्यतनविशेष अतिथि मान्यः गोपबन्धुमिश्र महोदयं प्रणमामि, प्रार्थयामि च। किञ्चित् उक्त्वा अस्माकं प्रेरयतु महोदय। म्यूट् अस्ति महोदय। वंदे संस्कृत मातरम। परम पूज्य स्वामीपाद अस्य 10 दिवसीय संस्कृत संभाषण वर्गस्य मुख्य शिक्षकः अस्मत् प्रियभाक् डॉक्टर विश्वजित् प्रामाणिक महोदय, अद्यतन मुख्य वक्तृ महोदय श्रीमान प्रणवानंद महोदय, संचालिका सुमना महोदया, पुनः ये केचन भिन्न भिन्न रूपेण अत्र उपस्थिताः स्वस्व मुखारविन्दतः संस्कृत संभाषण मुखेन आत्मानं प्रकटितवन्तः। किंच ये दूरस्थरीत्या स्थित्वापि संस्कृतेन आत्मानं योजितवन्तः, सर्वेभ्यः भूयो भूयः नमांसि व्याहरामि। अमैदं सौभाग्यं यत् सर्वैः भवद्भिः साकं प्रातः काले यदा जीवनस्य प्रारम्भः भवति, प्रतिदिनं नवीन सूर्यः आगच्छति, एकम् उत्साहम् आदाय तद्वत् अतीव प्रातः काले जीवनं संस्कृतं भवतु, मुखे संस्कृतम्, अंतःकरणे संस्कृतं, पुनः व्यवहारे संस्कृतम् इति एतादृश वातावरणं
भिन्न भिन्न स्थलेषु विद्यमानः वयम् एकत्र संस्कृतं जीवनं कर्तुं न केवलं भाषां वक्तुम् अपि तु जीवनम् अपि संस्कृतमयं कर्तुं मातुः शारदायाः भगवतः श्री रामकृष्ण परमहंस महोदयस्य किञ्च स्वामी विवेकानंद महोदयस्य मार्गम् अनुसरन्तः वयम् अत्र स्मः इति महत् सौभाग्यमिदम्। एते महामानवाः अस्मिन् भारतवर्षे आविर्भूय अस्मान् एकं मार्गं दर्शितवन्तः। कः सः मार्गः? यः मार्गः सनातनः, उत्तमः, सर्वविश्वकल्याणसाधकः। विश्वकल्याणं भारतस्य चिन्तनस्य आधारः। भारतवर्षं न केवलं कस्यचित् भारतीयस्य कृते अथवा जातिविशेषस्य कृते, वर्गविशेषस्य कृते, प्रान्तविशेषस्य कृते एव कल्याणं न चिन्तयति। यथा इदानीं नीतिश्लोकान् वयं श्रुतवन्तः, सर्वेषां कल्याणं भवतु, यस्य येषां न विद्या न तपो न दानम्, अर्थात् तपः, विद्या, दानं, गुणः, धर्मः सर्वेषां कृते आवश्यकः अस्ति। एतेषां सर्वेषाम् उत्तमानां गुणानाम् आधारः कः? आधारः किमर्थं? यथा जलम् अस्ति, जलं पानीयं चेत् जलस्य कृते आधारः अपेक्षते, पात्रम् अपेक्षते। पात्रं विना जलं कथं पश्यामः? एकं पात्रम् अपेक्षते। पात्रमपि शुद्धं भवेत्, अन्यथा जलमपि अशुद्धं भविष्यति। अतः सर्वेषाम् एतेषाम् उत्तमानां गुणानां, जीवनस्य कृते उपयोगिनां गुणानां, तत्र धर्मः, तपः, गुणः, स्वाध्यायः, विद्या, अध्ययनं, सर्वेषां कल्याणचिन्तनम् इति एते मानवीयाः गुणाः ये केचन स्वामिपादैः दर्शिताः, साक्षात् अवतारं स्वीकृत्य अत्र आगत्य ये मार्गं दर्शितवन्तः स्वामी परमहंस महोदयाः, किञ्च स्वामी विवेकानंद महोदयाः सम्पूर्णं विश्वं परिभ्रम्य सर्वतः तमेव समाचारं, तमेव सन्देशं, तमेव गुण विशेषं प्रचारितवन्तः। तेषां सर्वेषामपि गुणानाम् आधारः संस्कृतं। संस्कृते सर्वं किमपि अस्ति। इदानीं गीतायाः श्लोकान् वयं श्रुतवन्तः, अर्थात् सर्वविध चिन्तनस्य, सर्वविध उपयोगितायाः आधारः संस्कृतम्। अतः संस्कृतं भवति चेत् पुनः सर्वे क्रमशः सर्वेपि गुणाः शनैः शनैः पुनः आगच्छन्ति। संस्कृतम् एकं केवलं व्याजम् अस्ति, निमित्तम् अस्ति, सर्वेषां गुणानां पुनः तस्मिन्नेव पात्रे आगच्छन्ति। एतत् जीवनमपि एकं पात्रम्। अस्मिन् जीवने, अस्मिन् शरीरे अत्र मनः अपि अस्ति, बुद्धिः अपि अस्ति, विवेकः अस्ति, इन्द्रियाणि सन्ति। एकस्मिन् आधारे सर्वं किमपि ईश्वरेण निहितम् अस्ति। एतेषाम् उत्तमोत्तम उपयोगः भवतु, एतेषां सर्वेषां कल्याणाय उपयोगः भवतु। तदर्थम् उत्तमं चिन्तनम्, उत्तमः व्यवहारः, साधु जीवनं, संस्कृतं जीवनं भवतु। तदर्थं संस्कृतम् अपेक्षितम्। महान् सन्तोषः मया अनुभूयते यत् इदानीं चिकित्सालये अपि संस्कृतं, गृहिणी वदति संस्कृतं, प्रातःकाले रसगोलकम् अपि अस्माभिः स्वादिष्टं रसगोलकम् अपि अस्माभिः प्राप्तं, तेन व्याजेन मुखे स्वादु आगतम्। अतिथयः आगच्छन्ति, वयमपि अतिथयः भविष्यामः, रत्नमहोदयानां गृहं गत्वा तत्र रसगोलकं खादिष्यामः। पुनः मनीषमहोदयानां चिकित्सालयं गत्वा तत्र कोविड् विषये शिक्षणं प्राप्स्यामः। सुमनामहोदयाः आश्रमं गत्वा तत्रापि विविध संस्कारान् प्राप्नुमः। कल्याणी महोदयाः निकटं गत्वा तत्र गीताश्लोकान् अपि पठिष्यामः। स्वयंपादानां पार्श्वं गत्वा तत्र संस्कारम् आहरिष्यामः इति सर्वविध विविध जीवनस्य विविधः आयामः एतेन व्याजेन अस्माकं पार्श्वे आगच्छन्ति इति महान् सन्तोषः एषः। एतस्मिन् प्रसङ्गे ये कार्यरताः सन्ति, अस्माकं कार्यकर्तारः विविधेषु प्रसङ्गेषु प्रातःकालात् आरभ्य, यथा प्रणवानन्द महोदयः, यथा उक्तं विश्वजित महोदयेन, यत् आदिनम् अहोरात्रं कथम् एतस्य प्रसारः भवेत्,
यत् पुनः जीवनं सर्वेषाम् उत्तमं भवेत्। भारतवर्षं तथा आसीत् विश्वगुरुरूपेण प्रतिष्ठितम् आसीत्। कारणं किं? विश्वगुरुत्वं किं? गुरुत्वं किं? गुरुत्वं नाम सः एव गुरुः यः सर्वेषां विषये चिन्तयति, सर्वेषां कल्याणं चिन्तयति, आत्मनः कल्याणं न, सर्वेषां कल्याणं चिन्तयति निरपेक्षतया। सः एव गुरुः। भारतवर्षं तादृशः देशः, एषः देशः कुत्रापि एतादृशः देशः नास्ति। इदानीं युद्धकालः चलति। किं चलति इदानीं वयं पश्यामः कथं मानवः मानवं हन्ति, एकः मानवः अपरस्य मानवस्य घातकः भवति। इदानीं कीदृशं दृश्यं? कोरोना कारणेन सम्पूर्णं विश्वं आक्रान्तम् आसीत्। कथं जनाः मृताः अदृष्टशत्रुद्वारा। इदानीं दृष्टशत्रवः मानवः मानवस्य शत्रुः। अतः मानवः मानवस्य मित्रं भवतु। सर्वेषां कल्याणं सर्वे चिन्तयन्तु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कस्य दुःखभाग् भवेत्, एकोऽपि दुःखभाग् न भवेत्। तादृशम् उत्तमं चिन्तनं भारतवर्षस्य चिन्तनं, वैदिकं चिन्तनं, पारम्परिकं चिन्तनं, सनातनं चिन्तनं, तत्सर्वम् अपि संस्कृते, संस्कृतभाषायां निहितम् अस्ति, शास्त्रेषु निहितम् अस्ति, व्यवहारे निहितम् अस्ति, पञ्चतन्त्रे अस्ति, गीतायाम् अस्ति, उपनिषत्सु अस्ति। पूर्णरूपेण रत्नाकरः इव, समुद्रः इव, यत् वयम् इच्छामः सर्वं किमपि गुणं तत्र आहर्तुं शक्नुमः। अतः एतादृश अवसरे न केवलं संस्कृतभाषणद्वारा संस्कारस्य आनयनं, जीवने उत्तमतायाः आनयनं, उत्तमताद्वारा सर्वेषां सेवनं, सर्वेषां सेवा, धर्मः, तपः, आचरणं, शुद्धम् आचरणं, तत् कर्तुं संस्कृतम् एकम् उत्तमं साधनं भवतु। भवन्तः सर्वेपि यत्नशीलाः सन्ति एव। मादृशः जनः अपि भवद्भिः साकम् आत्मानं योजयित्वा अत्यन्तम् आनन्दम् अनुभवन् अस्मि। एतस्मिन् अवसरे भूयः भूयः सर्वेषां कृते धन्यवादान् विज्ञाप्य पुनः अग्रे अपि अभिनन्दनं कुर्मः। अग्रे अपि एवमेव मिलामः, आनन्देन मिलामः। आनन्दमयं सच्चिदानन्दरूपम् एव ब्रह्म तु सच्चिदानन्दरूपम् अस्ति, आनन्दमयं रूपम् अस्ति। सर्वे आनन्देन सर्वेषां कल्याणाय पुनः मिलामः इति एवम् उक्त्वा मम कृते एषः अवसरः भवद्भिः परिकल्पितः। पुनः पुनः धन्यवादं विज्ञाप्य विरमामि। धन्यवादः। नमो नमः। नमो नमः। बहु धन्यवादः महोदय। बहु प्रेरणाप्रदः भाषणम्। अनन्तरं देवश्री भगिनी अस्माकं महिषासुरमर्दिनी स्तोत्रं श्रावयति इदानीं। सर्वेभ्यः नमो नमः। मम नाम देवश्री, अहं छात्रा अस्मि। अहं पश्चिमबङ्गराज्यस्य हुगलीमण्डलस्य चन्दननगरनगरे निवसामि। अहम् एकं गीतं गायामि। अयि गिरिनन्दिनि नन्दितमेदिनि विश्वविनोदिनि नन्दनुते गिरिवरविन्देशिनोदिनि वासिनि विष्णुविलासिनि जिष्णुनुते भगवति हेशिथि कण्डकुडुम्बिनि भूरि कुडुम्बिनि भूरि कृते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते सुरवरवर्षिणि दुर्धरदर्शिनि दुर्मुखमर्षिणि हर्षरथे त्रिभुवनपोषिणि शङ्करतोषिणि किल्बिषमोषिणि घोषरथे धनुजनिरोषिणि दिथिसुतरोषिणि दुर्मुखशोषिणि सिन्धुसुते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते। धन्यवाद। बहु सुन्दरं, बहु शोभनं। धन्यवादः भगिनी। इदानीं प्रधानवक्ता श्री प्रणवानन्द महोदयम् अहं प्रार्थयामि, प्रणमामि च। कृपया किञ्चित् उक्त्वा अस्माकं प्रेरयतु महोदय। ॐ नमः श्रीयतिराजाय विवेकानन्दशूत्रये सच्चित्सुखस्वरूपाय स्वामिने
पूज्य स्वामीपादः, अस्माकं संस्कृतभारत्याः अखिलभारतीयाध्यक्ष परमादरणीय प्रोफेसर गोपबन्धु मिश्र महोदयः, अस्माकं परम प्रिय शिक्षकः डॉक्टर विश्वजित प्रामाणिक महोदयः, विवेकदर्शनं तथा च संस्कृतभारत्याः उभयोः आयोजनेन 10 दिनानि यावत् संस्कृतसम्भाषणवर्गे भागस्वीकृतवन्तः अस्मिन् समये ज्येष्ठेभ्यः मित्रेभ्यः कनिष्ठेभ्यश्च यथास्थाने यथा योग्यं कर्तव्यं विनिविद्य किञ्चित् वा वक्तुं प्रयत्नं करोमि। अस्माकं प्राथमिकपरिचय वयं सर्वे भारतीयाः। अस्माकं जन्मभूमि तन्नाम भारतम्। एषा भूमि केवलम् अस्माकं जन्मभूमि नास्ति, एषा भूमि अस्माकं पार्श्वे कर्मभूमि, देवभूमि, पुण्यभूमि। वयं जानीमः भारतस्य प्रतिष्ठिते संस्कृतं संस्कृतिस्तथा। भारतस्य संस्कृतेः रक्षणार्थं संस्कृतम् आवश्यकम्, अतः संस्कृतं पठनीयम्। संस्कृतमस्ति अस्माकं संस्कारयुक्तभाषा। संस्कार न भवामः चेत् अग्रे पदं स्थापितुं न शक्नुमः। वयं जानीमः यथा अस्माकम् अध्यक्षमहोदयेन उक्तं, रामायण महाभारतं गीता आदि पुस्तकानि आदि शास्त्राणि कया भाषा लिखितानि? सर्वाणि संस्कृतभाषा। भारतं ज्ञातुम् इच्छन्ति चेत् संस्कृतं पठनीयं, न चेत् अग्रे गन्तुं न शक्नुमः। अस्माकं पूर्व राष्ट्रपति डॉक्टर APJ अब्दुल कलाम महोदय कदाचित् ग्रीक देशं गतवान् आसीत्। यदा महोदय राष्ट्रपति आसीत्, ग्रीक देशं गत्वा तत्र विमानतः अवतरणसमये तस्मिन् देशस्य राष्ट्रपति तदानीन्तनकाले मिस्टर पेपिलिया स्वागतं करोति। स्वागतं स्वागतं, यवनानां देशे भवतां हार्दं स्वागतम्। विदेशी राष्ट्रपति संस्कृतेन भाषति। भारतस्य राष्ट्रपति डॉक्टर APJ अब्दुल कलाम महोदय शृणोति। विदेशीय राष्ट्रपति तस्य मुखे संस्कृतं श्रुत्वा अस्माकं राष्ट्रपति आश्चर्य तेन कौतूहलेन पृष्टवान्, भोः महोदय भवान् संस्कृतेन भाषति किम्? मिस्टर पेपिलियस महोदय उक्तवान्, आम्, कारणं भवान् भारतदेशस्य राष्ट्रपति महोदय, तस्य देशस्य मुख्यमस्ति संस्कृतं। संस्कृत अस्ति ज्ञानभण्डारम्, अतः मया किञ्चित् संस्कृतं पठितम्, अतः किञ्चित् वक्तुं प्रयासं करोमि। तदानीन्तन राष्ट्रपति APJ अब्दुल कलाम महोदय किञ्चित् लज्जायान उक्तं, महोदय क्षम्यताम्, अहं संस्कृतम् अवगच्छामि, परन्तु वक्तुं न शक्नोमि। तदनन्तरं डॉक्टर APJ अब्दुल कलाम यदा देशं प्रत्यागतवान्, तेन उक्तं, भो भारतीयः, एषा लज्जा, अस्माकं भाषा विदेशीय पठन्ति, विदेशी जना पठन्ति, और वयं त्यक्तवन्तः। तेन कारणेन वर्तमान भारते एषा दुर्दशा। आगच्छन्तु, वयं सर्वे संस्कृतं पठामः, संस्कृतद्वारा वयम् अग्रे गन्तुं शक्नुमः। इदानीं पश्यामः, सर्वत्र इदानीं संस्कृतवातावरणं भवति। यथा वयम् अस्माकं मुखारविन्दात् वयं सर्वे संस्कृतेन वदामः। 10 वर्षात् पूर्वमपि अस्माकं बङ्गप्रान्ते एषा स्थितिः न आसीत्। इदानीं सहस्रजनाः संस्कृतेन भाषन्ति। अस्माकं प्रयत्नः। संस्कृतं किम्? केचन वदन्ति संस्कृते किम् अस्ति? अरे भोः, संस्कृते किं नास्ति? चतुर्वेदाः पुराणानि सर्वोपनिषदस्तथा रामायणं भारतं गीता षड्दर्शनं किं नास्ति?
सर्वं संस्कृतम् अस्ति, संस्कृते। अतः वयं संस्कृतम् इदानीं वातावरणं वयं पश्यामः, सर्वत्र मठेषु मन्दिरेषु सर्वत्र संस्कृतम् अस्ति, किन्तु व्यवहारे नास्ति। यदा देवपूजां कुर्मः तदा बङ्गभाषायां वा हिन्दीभाषायां मन्त्रं वदामः वा? नैव। तर्हि देव तथा भक्तयोर्मध्ये सम्पर्कभाषा का? सा भाषा संस्कृतं। कारण देवा संस्कृतमेव जानन्ति, अन्ये भाषा न जानन्ति, अतः संस्कृतं पठनीयम्। इदानीं वयं पश्यामः सर्वत्र इदानीं संस्कृते अस्ति, केवलं न शैलविद्या, काव्यं, व्याकरणं, रामायणं, चतुष्षष्टि कला इत्यादि बहुविधा सन्ति, किन्तु वयं न पठामः चेत् कथं भवति? इदानीं स्वामी विवेकानन्द तेन किं कृतं? तेन सर्वत्र वेदान्तस्य प्रचारं कृतवान्। तेन उक्तं, भोः आगच्छ मनुष्य भव। किमर्थं मनुष्य भव किमर्थम् उक्तवान्? अस्माकं हस्तद्वौ पादद्वौ सर्वस्ति, किन्तु किमर्थं मनुष्य भव? स्वामी विवेकानन्दस्य चिन्तनं भिन्नम् आसीत्। इदानीन्तनकाले वयं पश्यामः, बहवः चिकित्सकः, इंजीनियर, तत्त्वशास्त्रज्ञः, शिक्षकः, अध्यापकः बहवः सन्ति, तथापि वयं स्वामी विवेकानन्दस्य चिन्तनं पश्यामः। स्वामी विवेकानन्द एकः दर्पणः, तस्य पुरतः दण्डायमानः भूत्वा वयम् एकवारं पश्यामः, वयं सम्यक् वा? अस्माकं चिन्तनं सम्यक् अस्ति वा? वयं सत्यं वदामः वा? वयम् असत्यस्य प्रयोगं न कुर्मः वा? देशप्रेम अस्माकम् अस्ति वा? सेवाभावः अस्माकं मध्ये अस्ति वा? स्वामी विवेकानन्दस्य इव दर्पणस्य पुरतः यदि प्रश्नं पृच्छामः, उत्तरम् आगच्छति। अतः स्वामी विवेकानन्देन उक्तं, आगच्छ मनुष्य भव। केवलं पादद्वयं, हस्तद्वयं, मुखं भवति न, मनुष्य संस्कारद्वारा भवति। अतः संस्कार कुत्र अस्ति? यदि संस्कृतं पठामः, संस्कृतं इस् द फोनेटिक लैंग्वेज, ध्वनिवर्धक भाषा। अतः आगच्छामः, वयम् आनन्देन वयं पठामः, अत्यन्त आनन्दम् अनुभवामि। भवन्तः 10 दिनानि यावत् सरल संस्कृतं पठितवन्तः, सरल भाषायां प्राथमिक पठामः वयम्। इदानीं गौडभाषास्य भाषायां न प्रयोगं न कुर्मः। इदानीं वयं कालान्तरे अग्रे गच्छामः, सामान्य सरल सम्भाषणतः वयं शास्त्रपर्यन्तं गन्तुं शक्नुमः, किन्तु प्रारम्भे वयं सरलभाषा वदामः। यदि वदामः हस्तौ द्वौ स्त, तेन अवगमने कष्टकरम्, तेन गम्यते, तेन अवगमने कष्टकरं, किन्तु हस्तद्वौ स्त अनुक्त्वा यदि वदामः हस्तद्वयम् अस्ति, तेन सर्वे अवगच्छन्ति। तेन गम्यते अनुक्त्वा यदि सः गच्छति वदामः चेत् तेन अवगमनं भवति। कालान्तरे शनैः शनैः अग्रे गच्छामः, अग्रे पठामः। मम विचारः इति भवन्तः अग्रे अग्रे आगच्छन्तु। अद्य समापनं दिनम् इति वयं वदामः। मम निवेदनम्, अद्य समापनं दिनं न, अद्य प्रतिज्ञा दिनम्। अद्य आरभ्य अस्माकं शिक्षकमहोदयेन यत् दत्तं बीजं, संस्कृतं बीजम्, अद्य आरभ्य तत् स्वीकृत्य वयम् अग्रे अग्रे गच्छामः। आजीवनम् एतद् बीजं स्वीकृत्य वयम् अग्रे गच्छामः। मम एकां कथाम् उक्त्वा अहं समापयामि। जगद्गुरु शंकराचार्य, तस्य नाम वयं जानीमः। जगद्गुरु शंकराचार्य एकस्य वृक्षस्य अधः उपविश्य सः तपो करोति स्म।
तस्मिन् समये तस्य शिष्यद्वयम् आगतम्। प्रथमशिष्य गुरुं दृष्ट्वा प्रणामं कृतवान्, द्वितीयशिष्य अपि तथैव कृतवान्। जगद्गुरु शंकराचार्य शिष्यं दृष्ट्वा अरे ओहो कुतः आगतवान् कुतः आगच्छति, तदा प्रथमशिष्य उक्तवान् अहम् इतः आगतवान्, द्वितीयशिष्यः वदति इतः आगतवान्। अस्तु मम किञ्चित् कार्यमासीत्, भवतः दर्शनं जातम्, इदानीं गृहं गच्छामि, तस्मात् पूर्वं भवान् किञ्चित् आशीर्वादं मह्यं यच्छतु। तदा जगद्गुरु शंकराचार्य स्वतः स्वामी अस्ति, सन्यासी अस्ति, तदा तर्कितवान् तस्य सूतात् इति झोलातः एकमुष्टि चनककला तस्मै ते प्रथमशिष्याय दत्तवान्। द्वितीयशिष्यः वदति प्रभो मह्यमपि ददातु, द्वितीयशिष्याय अपि दत्तवान्। प्रथमशिष्यः बहु आनन्दं प्राप्तवान्, द्वितीयशिष्यः अपि आनन्दं प्राप्तवान्। द्वौ गृहम् आगतवन्तौ। प्रथमशिष्यः गृहम् आगतवान्, गृहम् आगत्य चिन्तयति अरे प्रभु जगद्गुरु शंकराचार्येण मम दत्तम्, एतस्य सदुपयोगं करणीयं। तदा प्रथमशिष्यः किं कृतवान्, तस्य पूजागृहे गृहात् एका पेटिका आनीय तत्रैव तस्य चनककलाय सस्यकलाय स्थापितवान्। अनन्तरं पूजागृहे स्थापितवान्। प्रतिदिनं चन्दनं तुलसीपत्रं नकुलदाना यथा पूजा समये वयं दद्मः खलु, पूजां करोति, प्रतिदिनं करोति। द्वितीयशिष्यः अपि गृहम् आगत्य दृष्टवान् अरे प्रभु जगद्गुरु शंकराचार्य मह्यं दत्तवान्, एतस्य सदुपयोगं करणीयं। तेन किं कृतं, तस्य गृहस्य पृष्ठभागे एका भूमिखण्ड आसीत्। सः गृहस्य पृष्ठभागे भूमिखण्डं सः किमस्ति कर्षणं कृतवान्। कर्षणं कृत्वा तत् कलाय बीजे यत् कलाय संसबीजं दत्तं तत् सः रोपितवान्। कार्यं समाप्तं। 6 मासानन्तरं जगद्गुरु शंकराचार्य स्मृतवान् अरे अहं तु शिष्यद्वयस्य हस्ते दत्तवान् आसं सस्यकलाय चनककलाय। साक्षात् जगद्गुरु शंकराचार्य प्रथमशिष्यस्य गृहम् आगतवान्। प्रथमशिष्यः गुरुं दृष्ट्वा अत्यन्तः आनन्दितः, यथेष्टम् उपाचारं कृतवान्, उपविशतु स्वागतम्। अनन्तरं शंकराचार्येण पृष्टं भोः भवतः हस्ते 6 मासात् पूर्वम् एकमुष्टि शस्यकलाय दत्तवान्, स्मरति खलु? न, कुत्र स्थापितवान्? अहं स्थापितवान्, आनयतु। सः प्रथमशिष्यः साक्षात् पूजागृहं गृहात् पेटिका आनीतवान्। पेटिका उद्घाटयतु। यदा पेटिका उद्घाटितवान् तदा सम्पूर्ण चनककलाय कीटा खादितवन्तः, नष्टा, दुर्गन्धः जातः। तदा शंकराचार्यं किमपि न उक्तवान्, सः सस्य शिरसि उपरि स्थापितवान्। वदति चिन्तयति अहं किं कृतवान्, कस्मै दत्तवान्, उपयोगं कर्तुं न शक्तवान्। अस्तु चलतु द्वितीयशिष्यस्य गृहं गच्छामः। द्वितीयशिष्यस्य गृहमपि गुरु शंकराचार्य तथा प्रथमशिष्यः आगतवन्तः। द्वितीयशिष्यः अपि दृष्ट्वा सः अपि आश्चर्यचकितः, स्वागतं यथेष्ट उपाचारं कृतवान्। शंकराचार्य अपि तं पृष्टवान् भोः भवतः हस्ते चनककलाय दत्तवान्, तत् 6 मासात् पूर्वं भवान् किं कृतवान्? तदा द्वितीयशिष्यः तं स्वीकृत्य चलतु अस्माकं गृहस्य पृष्ठभागे। यदा गृहस्य पृष्ठभागे आनीतवान्, पूर्ण कृषिक्षेत्र सम्पूर्ण भूमिखण्ड कृषि फले फसले परिपूर्णः जातः, सम्पूर्ण हरितवर्णीयः। जगद्गुरु शंकराचार्यस्य मनसि आनन्दः, तस्य वरद हस्त आशीर्वाद हस्त द्वितीयशिष्यस्य शिरोपरि स्थापितवान्। मम कथा समाप्ता। 10 दिनानि यावत् अस्माकं प्रिय शिक्षक विश्वजित् महोदयेन पाठितवान्, सरलरूपेण आनन्देन पाठितवान्, भवन्तः पठितवन्तः। 10 दिनानि यावत् यत् संस्कृतबीजम् अस्मभ्यं दत्तं तत् कृत्वा इदानीं मौनं भवामः, न तस्य प्रयोगं कुर्मः। इत्युक्ते वयं प्रथमशिष्य भवामः, द्वितीयशिष्य भवामः। इदानीं प्रतिज्ञा प्रथमशिष्य भवामः चेत् सम्पूर्ण बीजं नष्टं भवति।
द्वितीयशिष्यं भवेम तर्हि तस्य सत् उपयोगं कृत्वा ग्रामं ग्रामं गच्छामः, नगरं नगरं गच्छामः, सर्वत्र संस्कृतस्य प्रसारयामः। तेन अहमपि संस्कृतज्ञ भविष्यामि, अग्रेपि अन्नानपि निर्मायामि। अतः भवन्तः आगच्छन्तु, अग्रे अग्रे गच्छामः। भवतां सर्वेभ्यः मम निवेदनम्, अत्र अद्य समापनं दिनं न, अद्य प्रतिज्ञादिनम्, अद्य आरभ्य आजीवनं मम कार्यं संस्कृतकार्यं। यत्किमपि यस्मिन् व्यवसाये वयं भवामः चिन्ता नास्ति, किन्तु मम सर्वत्र संस्कृतकार्यमेव मम चिन्तनम्। अतः सर्वेभ्यो नमो नमः। वदतु संस्कृतं, जयतु भारत। नमो नमो नमः। नमो नमः महोदय। अद्य समारोप अनुष्ठानस्य अन्तिमपर्वे किञ्चित् सूचना अस्ति। पूज्यपाद महाराज सूचनां ददाति इदानीं। महाराज परन्तु सूचनां विशेषसूचना अत्र, परन्तु अहं संस्कृतभाषायाम् इदानीं वदितुं न शक्नोमि, अतः क्षमा प्रार्थनीया, मम अपराधमार्जनीयम्। एक विशेष सूचना है जो हम लोग अभी, जैसे श्री प्रणवानंद जी ने बताया, इस संस्कृत समारोह आज नहीं, आज शुरुआत है। इसके हम लोग इसका आगे भी जारी रखेंगे। हम लोग विवेक दर्शन, जहाँ पे विवेकानंद स्टडी सर्कल तथा विवेकानंद अध्ययन समूह या विवेकानंद पाठ्यचक्र के सहारा में संस्कृत भारती में श्री गोपबंधु मिश्र, श्री प्रणवानंद जी, श्री विश्व प्रामाणिक के सहायता में जो शुरू किया है, हम लोग सोच लिया जो हर शनिवार अगले महीने से, अप्रैल महीने से हर शनिवार या सुबह 6 से 7 या शाम को 8 से 9 हम लोग हफ्ते में एक बार करके संस्कृत ये जो चर्चा हम लोग कर रहे हैं ये जारी रखेंगे। अप्रैल महीने से शुरू होगा हर शनिवार। तो हम लोग विवेक दर्शन व्हाट्सएप ग्रुप में डिटेल्स बाद में बताएंगे। हो सकते हैं कभी कभी हम लोग शनिवार सुबह करेंगे 6 से 7, हो सकते हैं कभी शनिवार शाम को करेंगे 8 से 9। और विवेक दर्शन का सैटरडे जो सत्र चलता है हिंदी और बांग्ला में, कोलंबो टू अल्मोड़ा और स्वामी शिशु संवाद, वो वैसे ही चलेगा जैसे संडे चलता है। तो विशेष सूचना है। अभी मैं श्री श्रमण चौधरी को मैं बताऊंगा, वो आगे सत्रों को आगे बढ़ाए। धन्यवादः महोदय। समारोप अनुष्ठाने अद्य अंशग्रहणकारिणां प्रति अहं संस्कृतभारत्याः पक्षतः हार्द्यधन्यवादं ज्ञापयामि। किमर्थं तेषां प्रयत्नम् अति सुन्दरम्, अति निष्ठापूर्णम्। अनन्तरं प्रातःकाले धैर्येण पाठनार्थम् अहं बहु कृतज्ञतां धन्यवादं च ज्ञापयामि। मान्य शिक्षकः मम भ्रातृप्रतिमः विश्वजित महोदयम्। अद्य बहु कर्मव्यग्रता मध्ये अपि अस्माकं मध्ये मान्य गोपबन्धु मिश्र महोदय, मान्य प्रणवानन्द महोदयमपि अद्य उपस्थिता अस्ति। तस्य कृते अहं बहु कृतज्ञतां ज्ञापयामि। तेषां भाषणमपि बहु प्रेरणादायकम्। अहं प्रणमम् अहं ज्ञापयामि, स्वीकरोतु महोदय। सर्वेषां मम प्रणामं, मम शुभाशयमपि अहं ज्ञापयामि। धन्यवादः। इदानीं शान्तिमन्त्रेण समापयतु विश्वजित महोदय। गीता पठामि। गीता अनन्त अस्तु महोदय। शीघ्रं करोतु महोदय, समयः बहु अभवत्। आम्, शीघ्रेण पठामि। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ 11ोऽध्यायः। 15 श्लोकतः 19 श्लोकपर्यन्तं शृणुयामि। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे
सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तम् पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कद्युतिमप्रमेयम् तमक्षरं परमं वेदितव्यं तमस्य विश्वस्य परं निधानम् तमप्ययश्वासतधर्मगोप्ता सनातनस्तं पुरुषो मतुमे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वां दीप्तहुतासवक्त्रं स्वतेजसा विश्वमिदं परन्तम्। नमो नमः। नमो नमः। धन्य शान्तिमन्त्रं वदामः। अहं वदामि, अनन्तरं सर्वे अनुवदन्तु। सर्वे भवन्तु सुखिनः, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे सन्तु निरामयः, सर्वे भद्राणि पश्यन्तु, सर्वे भद्राणि पश्यन्तु, कश्चित् दुःखभाग् भवेत्, ओम ॐ शान्ति शान्ति शान्तिः। श्रीरामकृष्णार्पणमस्तु। श्रीरामकृष्णार्पणमस्तु। पुनर्मिलामः। धन्यवाद धन्यवादः महोदय। धन्यवाद। पुनर्मिलामः। धन्यवादः। नमो नमः। पुनर्मिलामः। नमस्कारः। नमस्कारः। अध्यक्षमहोदय नमस्कारः। नमस्कारः। नन्दस्य आनन्दस्य महाराज प्रणवस्य बहु आनन्दं भवति। बहु आनन्दम्। मनीष महोदयस्य सम्यक् आसीत्। उत्तमं। पुनः नाटकं रत्ना महोदय, युञ्झु महोदय, बहु उत्तमं। नाटकमपि सम्यक् आसीत्। महिषासुरमर्दिनी स्तोत्रमपि सम्यक् आसीत्। अस्माकं कालिदास जने जने गीतमपि बहु सम्यक् आसीत्। बहु सम्यक्। धन्यवादः।